आदिनारसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां परम्पराः श्रीगुरुभ्यो नमः हरि ओम् यस्य वो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं शुक्लां वरदनं विष्णुं सदवन्नं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे देङ्गिरीगं स्मरामि यत्र योगेश्वरः कृष्णो यत्र वार्धो धनन्द्राः तत्र श्रीवृजो भूते ध्रुवाणी धर्मधर्मम श्रीदे सकलकल्याणभाजनं यत्रयाते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनं परिः लाभस्तेषां देहस्तेषां कुलस्तेषां पराभवः येषामिन्देवरस्यां हृदयस्थो जनार्दनाः आपदामवार्तारं साधारणं सर्वं पदा लोकाभ्यां श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते अक्षन्तलकल्लकतुनि कडवेसेन लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीगर्भाभ्यां नमः श्रीदेवृताभ्यां नमः नन्ददेवस्ताभ्यां नमः श्रीसीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः इंदाक మీకు ఇచ్చిన నీళ్ళు 3 సార్లు నీళ్ళు తాగి 4 సార్లు आजम्यागेतवाय नमः नारायणाय नमः माधवाय नमः हस्तं रक्षाल्यात्